यं स्तोत्रम्। ऋषिपुत्र उवाच। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कारिता चैव भूतभव्यभवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणि विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृशः श्रीमान् मार्तण्डसमतेजसा। हव्यकव्यवह त्वं हि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः। एकदृग्बहुदृग्भूत्वा कालः मृत्यो नमोऽस्तु ते। क्वचिद्दण्डी क्वचित् मुण्डी क्वचित् कालो दुराशदः। क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शाश्वतां धर्महेतुना। प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः। जपानां परमं जप्यं तत्त्वः चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुसुहृज्जनाः। पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता। न त्वा शक्ता इह स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मभृतां वरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। ऋषिपुत्र उवाच। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कारिता चैव भूतभव्यभवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणि विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृशः श्रीमान् मार्तण्डसमतेजसा। हव्यकव्यवह त्वं हि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः। एकदृग्बहुदृग्भूत्वा कालः मृत्यो नमोऽस्तु ते। क्वचिद्दण्डी क्वचित् मुण्डी क्वचित् कालो दुराशदः। क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शाश्वतां धर्महेतुना। प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः। जपानां परमं जप्यं तत्त्वः चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुसुहृज्जनाः। पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता। न त्वा शक्ता इह स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मभृतां वरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। ऋषिपुत्र उवाच। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कारिता चैव भूतभव्यभवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणि विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृशः श्रीमान् मार्तण्डसमतेजसा। हव्यकव्यवह त्वं हि। प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः एकदृग्बहुदृग्भूत्वा कालः मृत्यो नमोऽस्तु ते। क्वचिद्दण्डी क्वचित् मुण्डी क्वचित् कालो दुराशदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शाश्वतां धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं तत्त्वः चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुसुहृज्जनाः पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता न त्वा शक्ता इह स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मभृतां वरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। ऋषिपुत्र उवाच त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कारिता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणि विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृशः श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवः त्वं हि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः एकदृग्बहुदृग्भूत्वा कालः मृत्यो नमोऽस्तु ते। क्वचिद्दण्डी क्वचित् मुण्डी क्वचित् कालो दुराशदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शाश्वतां धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं तत्त्वः चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुसुहृज्जनाः पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता न त्वा शक्ता इह स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मभृतां वरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। ऋषिपुत्र उवाच त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्ता कारिता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणि विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृशः श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवः त्वं हि प्रभविष्णो नमोऽस्तु ते। पापहन्ताव्रती श्राद्धि नित्ययुक्तो महातपाः एकदृग्बहुदृग्भूत्वा कालः मृत्यो नमोऽस्तु ते। क्वचिद्दण्डी क्वचित् मुण्डी क्वचित् कालो दुराशदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शाश्वतां धर्महेतुना प्रत्यक्षं दृश्यते देव त्वद्विना न च सिद्ध्यति। देवानां परमं दैवं तपसां परमं तपः जपानां परमं जप्यं तत्त्वः चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुसुहृज्जनाः पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता न त्वा शक्ता इह स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु एको धर्मभृतां वरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। इति यं स्तोत्रं सम्पूर्णम्।